अस्य श्री त्रैलोक्य मंगल सूर्य कवच महामंत्रस्य ब्रह्मा ऋषि अनुष्टुप छंदः श्री सूर्य नारायणो देवता धर्मार्थ काम मोक्ष चतुर्विध फल सिद्ध्यर्थे यशो आरोग्य रक्षणे जपे विनियोगः। ह्रां अंगुष्ठाभ्यां नमः। ह्रीं तर्जनीभ्यां नमः। ह्रूं मध्यमाभ्यां नमः। ह्रैं अनामिकाभ्यां नमः। ह्रौं कनिष्ठकाभ्यां नमः। ह्रः करतलकरपृष्ठाभ्यां नमः। हां हृदयाय नमः। ह्रीं शिरसे स्वाहा। हूं शिखाय वौषट्। ह्रैं कवचाय हूं। ह्रौं नेत्रत्रयाय औषट्। ह्रः अस्त्राय फट्। सांब सांब महाबाहो शृणु मे कवचं शुभम। त्रैलोक्य मंगलं नाम कवचं परमाद्भुतं। यज्ञात्वा मंत्रवित् सम्यक् फलमाप्नोति निश्चितं। यद्धृत्वा च महादेवो गणानामधिको भवत्। पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा। एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुप् उदाहृता। श्रीसूर्यदेवता चात्रा सर्वदेव नमस्कृता। यशो आरोग्य मोक्षेषु विनियोगः प्रकीर्तिता। प्रणवो मे शिरः पातु गृणिर्मे पातु फालकम्। सूर्यो व्यान्नयनद्वन्द्व आदित्यः कर्णयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरः। चंद्रबिंबं विषादाद्यं पातु मे गुह्यदेशकम्। अक्षरसौ महामंत्र सर्वत्र तेषु गोपितः। शिरो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामंत्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद्गुह्यातरो मंत्रो वाञ्छाचिन्तामणिस्मृतः। शिष्यादिपादपर्यन्तं सदा पातु मनूत्तमा। इति मे कथितं दिव्यं त्रिषु लोकेषु दुर्लभम्। श्रीपदं कांतिदं नित्यं धनारोग्य विवर्धनं। कुष्ठादिरोगशमनं महाव्याधिविनाशनम्। त्रिसंध्यञ्च यप्पटे नित्य मरोगी बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत्तस्य कवचस्य धारणात्। भूतप्रेतपिशाचाच्च यक्षगन्धर्वराक्षसः। ब्रह्मराक्षसभेताळ न दृष्टिमपि तं क्षमा। दूरादेवा पलायन्ते तस्य सङ्कीर्तनादपि। भूर्जपत्रे समालिख्य रोचनागरुकुङ्कुमै। रविवारे च सङ्क्रान्त्यां सप्ताम्यां च विशेषितः।
धारयेत् साधकश्रेष्ठ श्री सूर्यस्य प्रियो भवेत् त्रिलोहमज्जगं कृत्वा धारये दक्षिणेकरे शिखाया माधवा कंठे सोपि सूर्यो न संशया इति देकंधितः सांबा त्रैलोक्यं मंगलाभिदं कवचमु दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं योजपेत् सूर्यमुत्तमं सिद्धिर्हि जायते तस्य कल्पकोटिशतैरपि इति श्री ब्रह्मयामिले त्रैलोक्यमङ्गलनाम सूर्यकवचं सम्पूर्णम्। अस्य श्री त्रैलोक्य मंगल सूर्यकवच महामंत्रस्य ब्रह्मा ऋषि अनुष्टुप् छन्दः श्री सूर्य नारायणो देवता धर्मार्थ काम मोक्ष चतुर्विध फल सिद्ध्यर्थे यशो आरोग्य रक्षणे जपे विनियोगः। ह्रां अंगुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः ह्रूं मज्जमाभ्यां नमः ह्रैं अनामिकाभ्यां नमः ह्रौं कनिष्ठकाभ्यां नमः ह्रः करतलकरपृष्ठाभ्यां नमः हां हृदयाय नमः ह्रीं शिरसे स्वाहा हूं शिखाय वौषट् ह्रैं कवचाय हूं ह्रौं नेत्रत्रयाय औषट् ह्रः अस्त्राय फट्। सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्य मंगलं नाम कवचं परमाद्भुतं यज्ञात्वा मंत्रवित् सम्यक् फलमाप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिको भवत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुप् उदाहृता श्रीसूर्यदेवता चात्रा सर्वदीव नमस्कृता यशो आरोग्यमोक्षेषु विनियोगः प्रकीर्तिता प्रणवो मे शिरः पातु गृणिर्मे पातु फालकम् सूर्यो व्यान्नयनद्वन्द्व आदित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरः चंद्रबिंबं विषादाद्यं पातु मे गुह्यदेशकम् अक्षरसौ महामंत्र सर्वत्र तेषु गोपितः शिरोवह्नि समायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामंत्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद्गुह्यातरो मंत्रो वाञ्छाचिन्तामणिस्मृतः शीर्ष्यादिपादपर्यन्तं सदा पातु मनुत्तमा इति मे कथितं दिव्यं त्रिषु लोकेषु दुर्लभम्
శ్రీపదం కాంతిదం నిత్యం ధనారోగ్య వివర్ధనం కుష్ఠాది రోగశమనం మహావ్యాధి వినాశనం త్రిసంధ్యం చ యప్పటే నిత్య మరోగీ బలవాన్ భవేత్ బహునా కిమిహోక్తేన యద్యన్మనసి వర్తతే తత్సర్వం భవేత్ తస్య కవచస్య ధారణాత్ భూత ప్రేత పిశాచాచ్చ యక్ష గంధర్వ రాక్షసః బ్రహ్మరాక్షస భేతాళ నదృష్టిమపితం క్షమా దూరదేవా పలాయంతే తస్య సంకీర్తనాదపి భూర్జపత్రే సమాలిఖ్య రోచనాగరు కుంకుమై రవివారే చ సంక్రాంత్యాం సప్తమ్యాం చ విశేషితః ధారయేత్ సాధక శ్రేష్ఠ శ్రీ సూర్యస్య ప్రియో భవేత్ త్రిలోహమజ్జగం కృత్వా ధారయే దక్షిణేకరే శిఖాయా మాధవా కంఠే సోపి సూర్యో న సంశయా ఇతి దే కంధిత సాంబా త్రైలోక్యం మంగళాభిదం కవచము దుర్లభం లోకే తవ స్నేహాత్ ప్రకాశితం అజ్ఞాత్వా కవచం దివ్యం యోజపేత్ సూర్యముత్తమం సిద్ధిర్హి జాయతే తస్య కల్పకోటిశతైరపి ఇతి శ్రీ బ్రహ్మయామిళే త్రైలోక్య మంగళనామ సూర్యకవచం సంపూర్ణం.